संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम पंचमी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी पंचमी विभक्ति प्रयोग का और कई संदर्भों का परिचय प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं पंचमी विभक्तेः प्रयोगान् पठितवन्तः। यथा नलिकायाः जलं पतति, वानरः भवनात् कूर्दति। एवं विभागः भवति तदा पंचमी विभक्तिः भवति। यस्मात् भयं भवति तस्य पंचमी विभक्तिः भवति। यस्मात् रक्षति तस्य पंचमी विभक्तिः भवति। वयम् एतस्य प्रयोगं पठितवन्तः। इदानीम् अग्रिमम् अंशं पश्यामः। ग्रामात् बहिः साधुः निवसति। विद्यालयात् बहिः यानानि गच्छन्ति। मम गृहात् बहिः आम्रवृक्षः अस्ति। मम प्रकोष्ठात् बहिः कोलाहलः भवति। बहिः गृहात् बहिः बालकाः क्रीडन्ति। भवनात्, गृहात्, नलिकायाः इति पंचमी विभक्ति रूपाणि सन्ति। बहिः, बहिः इति एकम् अव्ययम् अस्ति। यदा बहिः इति अव्ययस्य उपयोगः भवति तदा तस्मात् पूर्वं यः शब्दः भवति तस्य पंचमी विभक्तिः भवति। वयम् एकम् अभ्यासं कुर्मः। ग्रामः बहिः मेला इति अस्ति। ग्रामात् बहिः मेला अस्ति। सरोवरात् बहिः सिकता अस्ति। ग्रामः मेला वदन्तु। ग्रामात् बहिः मेला अस्ति। सरोवरः सिकता। सरोवरात् बहिः सिकता अस्ति। गृहं धेनुः। गृहात् बहिः धेनुः अस्ति। नगरं मन्दिरम्। नगरात् बहिः मन्दिरम् अस्ति। प्रकोष्ठः कोलाहलः। प्रकोष्ठात् बहिः कोलाहलः अस्ति। नगरी आश्रमः। नगर्याः बहिः आश्रमः अस्ति। नदी तीरम्। नद्याः बहिः तीरम् अस्ति। बहिः इति अव्ययस्य उपयोगं कृत्वा एकमेकं वाक्यं वदन्तु। भवान् वदतु। मम गृहात् बहिः क्षेत्रमस्ति। समीचीनम्। मन्दिरात् बहिः भक्ताः सन्ति। शालायाः बहिः उद्यानम् अस्ति। भवती वदतु। मन्दिरात् बहिः धेनुः अस्ति। मम गृहात् बहिः वृक्षः अस्ति। मम कक्षायाः बहिः क्रीडाङ्गणम् अस्ति। बहिः एक अव्यय है जिसका अर्थ है बाहर। जब इस अव्यय का प्रयोग किया जाता है तब उससे पहले पंचमी विभक्ति का प्रयोग होता है।
अहं कानिचन वाक्यानि वदामि, सावधानेन शृण्वन्तु। सायंकालात् पूर्वं भवतः गृहम् आगन्तुं न शक्नोमि। सोमवासरात् पूर्वं परीक्षा भविष्यति किम्? योगिनः सूर्योदयात् पूर्वम् उत्तिष्ठन्ति। पूर्वम् एतस्य प्रयोगेन पंचमी विभक्तिः भवति। यथा सूर्योदयात् पूर्वं, पूर्वम् इति आगच्छति, तस्मात् पूर्वं यः शब्दः भवति तस्य पंचमी विभक्तिः भवति। यथा सोमवासरात् पूर्वं परीक्षा भविष्यति, सोमवासरात् पूर्वं। तथैव स्नानात् परं मम माता पूजां करोति, परीक्षायाः परं मम अनुजः क्रीडति। स्नानात् परम् अहं विष्णुसहस्रपाठं वदामि। पूर्वं परम् एतयोः प्रयोगेन पूर्वशब्दस्य पंचमी विभक्तिः भवति। इदानीम् एतस्य उपयोगं कृत्वा कानिचन वाक्यानि वदामः। पाठनात् पूर्वं शिक्षकः सज्जतां करोति। पाकात् पूर्वं माता धान्यं स्वच्छीकरोति। पाकात् पूर्वं धान्यं स्वच्छीकरोति। स्नानात् परं सः मन्त्रं वदति। परीक्षायाः परं छात्रः क्रीडति। पूर्वं परं। पाठनात् पूर्वं वदन्तु। पाठनात् पूर्वं शिक्षकः सज्जनात् करोति। सज्जतां करोति। सज्जतां करोति। पाकात् पूर्वं धान्यं स्वीकरोति। पाकात् पूर्वं धान्यं स्वीकरोति। स्नानात् परं सः मन्त्रं वदति। स्नानात् परं सः मन्त्रं वदति। परीक्षायाः परं छात्रः क्रीडति। परीक्षायाः परं छात्रः क्रीडति। पूर्वम, परम, इनके प्रयोग में भी पंचमी विभक्ति का प्रयोग होता है। इदानीं पूर्वं परम् इति उपयोगेन भवन्तः वाक्यानि वदन्तु। भवती वदतु। अहं भोजनात् पूर्वं श्लोकं वदामि। सूर्यास्तात् पूर्वम् अहं गृहम् आगच्छामि। अहं क्रीडायाः पूर्वं पठामि। क्रीडायाः पूर्वम् अहं व्यायामं करोमि। पठनात् परम् अहं बहिः गच्छामि। क्रीडायाः परम् अहं पठामि। मम अनुजः कार्यात् ऋते स्थातुं न शक्नोति। बालकः क्रीडायाः ऋते किमपि न करोति। मानवः सुखात् ऋते किमपि न इच्छति। ऋते ऋते इति अव्ययम् अस्ति। ऋते अव्ययात् पूर्वं यः शब्दः भवति तस्य पंचमी विभक्तिः भवति।
परिश्रमः फलम्। परिश्रमः उत्तमं फलं। वदन्तु। परिश्रमात् कृते उत्तमं फलं न भवति। सूर्यः दिवसः। सूर्यात् कृते दिवसः न भवति। जलं जीवनं। जलात् कृते जीवनं न भवति। गृहिणी गृहम्। गृहिण्याः कृते गृहं न भवति। तरुः मार्गे छाया। मार्गे छाया न भवति। ऋते इति अव्ययमस्ति। तस्मात् पूर्वं परिश्रमः, सूर्यः, जलं, गृहिणी, तरुः इति शब्दाः सन्ति। अतः वयं पंचमी विभक्ति रूपं योजयित्वा वाक्यानि उक्तवन्तः। ऋते इति अव्ययात् पूर्वं परिश्रमः, परिश्रमात्, सूर्यः, सूर्यात्, जलं, जलात्, गृहिणी, गृहिण्याः, तरुः, तरोः इति पंचमी विभक्ति रूपाणि योजितवन्तः। अवगतं वा? सा महिला प्रातःकालात् आरभ्य कार्यं करोति। दशमदिनाङ्कात् आरभ्य भगिन्याः गृहे यज्ञोपवीत कार्यक्रमः अस्ति। दशम्याः आरभ्य ग्रामे मेला अस्ति। आरभ्य आरभ्य इति अव्ययात् पूर्वमपि पंचमी विभक्तिः भवति। विश्वविद्यालये मार्गशीर्ष मासात् आरभ्य स्पर्धाः भवन्ति। गुर्जर प्रदेशे अश्विन मासात् आरभ्य नवरात्रि महोत्सवः भवति। विद्यालयेषु सेप्टेम्बर मासात् आरभ्य परीक्षाः भवन्ति। आरभ्य आरभ्य इति अव्ययमस्ति। तस्मात् पूर्वं यः शब्दः आगच्छति तस्य अपि पंचमी विभक्तिः भवति। चैत्रमासः वसंत ऋतुः। चैत्रमासात् आरभ्य वसंत ऋतुः अस्ति। वदन्तु। चैत्रमासात् आरभ्य वसंत ऋतुः अस्ति। सोमवासरः कार्यक्रमः। सोमवासरात् आरभ्य कार्यक्रमः अस्ति। पूर्णिमा मेला। पूर्णिमायाः आरभ्य मेला अस्ति। उत्तमम्। एवमेव आरभ्य इति अव्ययात् पूर्वं चैत्रमासः, सोमवासरः, पूर्णिमा इति शब्दाः सन्ति। आरभ्य अव्ययात् पूर्वं चैत्रमासः इति शब्दः अस्ति। अतः चैत्रमासात् आरभ्य, सोमवासरात् आरभ्य, पूर्णिमायाः आरभ्य इति वयम् उक्तवन्तः। ज्ञातं खलु? इदानीम् आरभ्य इति अव्ययस्य उपयोगं कृत्वा भवन्तः वाक्यानि वदन्तु। मम विद्यालये सोमवासरात् आरभ्य क्रीडोत्सवः अस्ति। मम गृहे शनिवासरात् आरभ्य कार्यक्रमाः भविष्यन्ति। उत्तमम्। मार्च मासात् आरभ्य वार्षिकपरीक्षाः भवन्ति। गतमासात् आरभ्य अहं योगासनं करोमि। सोमवासरात् आरभ्य अहं शीघ्रम् उत्तिष्ठामि। पंचमी विभक्ति विषये भवन्तः ज्ञातवन्तः। बहु समीचीनम्। आरभ्य
यह भी एक अव्यय है। इसके प्रयोग में भी पंचमी विभक्ति का प्रयोग होता है। वयम् एकं सुभाषितं शृणुमः। न चोरहार्यं न च राजहार्यं न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारे व्यये कृते वर्धत एव नित्यम् व्यये कृते वर्धत एव नित्यम् व्यये कृते वर्धत एव नित्यम् विद्याधनं सर्वधनप्रधानम् विद्याधनं सर्वधनप्रधानम् विद्याधनं सर्वधनप्रधानम् न चोरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारे व्यये कृते वर्धते एव नित्यम् विद्याधनं सर्वधनप्रधानम् विद्याधनं सर्वधनप्रधानम्। अस्मिन् सुभाषिते सुभाषितकारः विद्यायाः महत्त्वं प्रतिपादयति। जनेन अर्जितं भौतिकं धनं व्यये कृते नष्टं भवति, किन्तु विद्याधनम् एकं विशिष्टं धनमस्ति। तस्य यावत् अपि व्ययः भवति तावत् वर्धते एव। पुनश्च भौतिकं धनं चोरः चोरयति, राजा कररूपेण अपहरति, सहोदराः बान्धवाश्च तस्य विभाजनम् इच्छन्ति। अतः धनिकः सर्वदा धनं नष्टं भवेत् इति चिन्तातुरः भवति। धनस्य रक्षणार्थं विविधान् उपायान् करोति, तथापि सः चिन्ताक्रान्तः एव भवति। किन्तु एकः विद्याविभूषितः विद्वान् पुरुषः सर्वदा प्रसन्नचित्तः चिन्तामुक्तः च भवति। कारणं तस्य विद्याधनं चोरः चोरयितुं न शक्नोति, राजा अपहर्तुं न शक्नोति, बान्धवाः विभक्तुं न शक्नुवन्ति, अपि च व्यये कृते वर्धते एव। अतः एव विद्याधनं सर्वधनप्रधानम् इति वदति सुभाषितकारः। सुभाषित का अर्थ, विद्या एक ऐसा धन है जिसे न तो कोई चोर चुरा सकता है और न तो उसका विभाजन भाइयों के बीच किया जा सकता है। विद्या का कोई अतिरिक्त भार भी नहीं होता है। विद्या धन का जितना व्यय किया जाए वह उतना ही बढ़ता है। इसलिए विद्या रूपी धन को सभी धनों में श्रेष्ठ माना जाता है। अहम् एकां कथां वदामि। महाराजः युधिष्ठिरः राजसूययज्ञं कृतवान्। सर्वेभ्यः यथेष्टं दानं कृतवान्। युधिष्ठिरस्य यज्ञस्य दानशीलतायाः च प्रसिद्धिः सर्वत्र प्रसृता। यज्ञः निर्विघ्नं समाप्तिं गतः इति सन्तुष्टाः सन्तः पाण्डवाः
श्रीकृष्णेन सह राजसभायाम् उपविष्टाः आसन्। राजसभायाः एकस्मिन् कोणे यज्ञवेदिः आसीत्। अग्निः शान्तः आसीत्। परितः महान् भस्मराशिः। तदा एव तत्र एकः विशिष्टः प्राणी प्रत्यक्षः भवति। तस्य अर्धं शरीरं सुवर्णमयम् आसीत्, अर्धं सामान्यम् आसीत्। वस्तुतः एषः नकुलः आसीत्। युधिष्ठिरः अन्ये पाण्डवाः च तमेव प्राणिनम् अवलोकयन्ति। सः नकुलः यज्ञवेदी समीपं गतवान्। भस्मराशौ पतित्वा पुनः पुनः लुण्ठनं कृतवान्। विस्मितः युधिष्ठिरः श्रीकृष्णं पृष्टवान्, भगवन्, कोऽयं प्राणी कुतः आगतः? कथम् अस्य अर्धं शरीरं सुवर्णमयम् अस्ति? श्रीकृष्णः मन्दहासपूर्वकम् उक्तवान्, भवान् तमेव पृच्छतु इति। युधिष्ठिरः नकुलं पृष्टवान्, रे नकुल, कुतः आगतः? भवतः अर्धं शरीरं सुवर्णमयं कथम् अस्ति? भवान् किमर्थं भस्मराशौ एवं लुण्ठति इति? तदा नकुलः मनुष्यवाचा उक्तवान्, शृणोतु राजन्, अहं दशार्णदेशात् आगतः। तस्मिन् देशे 10 वर्षेभ्यः वृष्टिः नाभवत्। भीषणः दुर्भिक्षः आगतः। पशवः मृताः। क्षुत्पिपासया जनाः अपि मरणासन्नाः अभवन्। बिन्दुमात्रमपि जलं कुत्रापि न दृश्यते स्म। तस्मिन् ग्रामे एकः ब्राह्मणपरिवारः वसति। परिवारे 3 जनाः आसन्, ब्राह्मणः, ब्राह्मणी, पुत्रः च। 3 अपि सात्विकाः। ते अपि मासात् क्षुत्पीडिताः आसन्। एकस्मिन् दिने ब्राह्मणः महता प्रयासेन भिक्षारूपेण 3 मुष्टिपरिमितान् यवान् प्राप्तवान्। ब्राह्मणी यवान् पेषयित्वा रोटिकाः कृतवती। 3 अपि भोजनार्थम् उपविष्टाः। तस्मिन् समये एव द्वारे कश्चन अतिथिः दृष्टः। भवती भिक्षां देहि इति सः याचनां कुर्वन् आसीत्। ब्राह्मणः बुभुक्षितः आसीत्। तथापि सः चिन्तितवान्, एषः अतिथिः अस्ति, तस्य स्वागतम् इति मम गृहस्थधर्मः खलु, अतः मया तस्मै सन्तोषः दातव्यः इति। अतः ब्राह्मणः स्वरोटिकां भिक्षुकाय दत्तवान्। भिक्षुकः रोटिकां खादितवान्। तथापि सः तृप्तः न अभवत्। सः पुनः अपि रोटिकां याचते। ब्राह्मणी चिन्तितवती, मम पतिः गृहस्थधर्म अनुसारम् आचरितवान्, अतः मया अपि सः अनुसरणीयः इति। ब्राह्मणी अपि स्वरोटिकां भिक्षुकाय दत्तवती। इतोपि भिक्षुकः न तृप्तः। इदानीं ब्राह्मणबालस्य परीक्षाकालः। बुभुक्षितः सन् अपि सः स्वस्य रोटिकां भिक्षुकाय दत्तवान्। भिक्षुकः गतवान्। तस्मिन् दिने पीठस्य उपरि किञ्चित् पिष्टं पतितम् आसीत्। अहं तत्र लुण्ठनं कृतवान्। किञ्चिदेव पिष्टम् आसीत्, अतः मम अर्धं शरीरं सुवर्णमयम् अभवत्। युधिष्ठिरः राजसूययज्ञं कृतवान् इति अहं श्रुतवान्।
युधिष्ठिरः पुण्यकार्यं कृतवान् इति श्रुत्वा मम पूर्णं शरीरं सुवर्णमयं कर्तुम् अहम् अत्र आगतवान्। भस्मराशौ लुण्ठनं कृतवान्, किन्तु मम प्रयत्नः विफलः जातः इति। एतत् वृत्तान्तं श्रुत्वा युधिष्ठिरः श्रीकृष्णस्य मुखं दृष्टवान्। श्रीकृष्णस्य मुखे अर्थपूर्णं हास्यम् आसीत्। युधिष्ठिरः तस्य उद्देशं ज्ञातवान्। तस्य दानशीलतायाः अहङ्कारः अपगतः। श्रीकृष्णः उक्तवान्, दानपरीक्षा तु दुर्भिक्षे। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद। Thank you.